सहस्रशीर्षा पुरुषस्सहस्राक्षस्सहस्रपात् स भूमिं विश्वतो वृत्वाद्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्तेषा नो यदन्येनातिरोहति एतावानस्य महिमा अतोऽध्यायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं त्रिपादोऽध्व उदयित्पुरुषः पादोऽस्तेहा भवत्पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि तस्माद्विराळ जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इत्थमः शरद्धविः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारुषयश्च ये तस्माद्यज्ञात् सर्वभूतः सम्भृतं प्रसदाज्यं पशुंस्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतरुचः सामानि जज्ञिरे छन्दान्ति जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचोभयादतः गावो ओहजज्ञिरे तस्माज्जाता अजावयाः यत्पुरुषं यदुःखव्यकल्पयन् मुखं किमस्य कौ बाहू कावोरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा आलोकां कल्पयन् सप्तास्यासन् परिधयस्त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वाना अबद्धन् पुरुषं पशुम् ॐ यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्या आसन् देहनाकं महिमानस्तजन्त यत्र पूर्वे साध्यास्तन्ति देवाः हरिः ॐ।